योगं निपुणं समाहितः तन्नाद्यगच्छं यत आत्मसम्भवः ततोऽस्म्यहं तच्चरणं सवीयुषां भवच्चिदं स्वस्तेनं सुमङ्गलं यो ह्यात्ममाया विभवं स्वपर्यगादे यथा नभस्वान्तमथा परे कुतः नाहं यूयं यदृतां गतिं विदुः न वामदेव किमुता परे सुराः तमन्माययामोहितबुद्धयस्थितं विनर्मितं चात्मसमं विजर्गहे यस्यावतारकर्माणि गायन्ति ह्यस्मदादयः नयं विन्दन्ति तत्त्वेन तस्मै भगवते नमः एषा आद्यः पुरुषः कल्पे कल्पे सृजत्यतः आत्मन्यात्मनात्मानं सम्यक् जपादि च विशुद्धं केवलं ज्ञानं सम्यक् सम्यगवस्थितं सत्यं पूर्णमनाद्यन्तं निर्गुणं नित्यमद्वयं विषये विदन्ति मुनिनः प्रशान्तात्मेन्द्रियाशयाः यदा तदेवासक्तैः तिरोधीयेत विप्लुतम् आद्यावतारं पुरुषं परस्य कालस्वभावः सदसन्मनश्च द्रव्यं विकारो गुण इन्द्रियाणि विराट्स्वराट्स्थास्तु च विष्णुभुक्नः अहं भवो यज्ञिमे प्रदेशाः रक्षादयो ये भवतादयश्च स्वर्लोकपालाः खगलोकपालाः लोकपालाः स्थललोकपालाः गन्धर्वविद्याधरचारणेशाः ये यक्षरक्षोरगनागनाथाः देवार्षीणां शपःपितॄणां दैत्येन्द्रसिद्धेश्वरदानरेन्द्राः अन्ये च ये प्रेतविशालिभूता पुष्पाण्डजालो मृगपक्षधीशाः यत्किञ्च लोके भगवन् महस्वते ओजःसहस्रत्वलक्षमावते श्रीविभूत्यात्मविगतमुदाहरणं तत्त्वं वरं रूपवदस्वरूपं प्राधान्यतो यादृशावनन्दी लीलावतारान् पुरुषस्य भूम्नः आपीयतां कर्णकषाय शोषाणे अनुक्रमिष्ये तैवान् शुभेशाने श्रीमद्भागवते महापुराणे पारमहंससंहितायां द्वितीयस्कन्धे षष्ठोऽध्यायः श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः गोविन्दा ब्रह्मोवाच यत्रोज्जलः क्षितितलोद्धरणाय बिभ्रते द्रौडीं तनुं सकलयज्ञमयीमनन्तः अनन्तमहार्णवोपागतमादिदैक्यं तं दृष्ट्या विभवतिरधनोददार जातोरुचे रजनीयते सुजमां सुयज्ञः आहूति सूनुः अमरणानथ दक्षिणाय लोकत्रयस्य महती महरत्रिजार्तिं स्वायम्भवेन मन्ना हरिरित्यनुक्तः यज्ञे च कर्तमगृहे द्विजदेवहूत्यां श्रीभिः समं न कपिलात्मगतिं स्वमात्रे ऊचे यात्मशमनं गुणसक्तपङ्कम् अस्मिन् विधूय कपिलस्य गतिप्रभेदे अत्रेण मत्यमभिकाङ्क्षराः तुष्टो दत्तो मयाहमिदीयं भगवान् सदत्तः यत्पादपङ्कजपरागपवित्रदेहाः योगर्दिमापुरुभयीं विदुभैर्याद्याः तप्तं तपो विविधलोकसिदीक्षयामे आदौ सनात्स्वतपसः सजदस्सनोऽभूत् प्राक्कल्पसंप्लवविनष्टविहात्मतत्त्वं सम्यक् जगादमुनयो यददक्षतात्मन्ये धर्मस्य दक्षवितर्यजनिष्ठमूर्त्यां नारायणो नरगिरि स्वतपः प्रभावः दृष्ट्वात्मनो भगवतो नियमावलोकं देव्यस्त्वनङ्कवितना घटिमुण्डशेकुः कामं दहन्ति कृतिनो नदरोषदृष्ट्या दोषं दहन्तमुदतेन दहन्त्यसख्यं सोऽयं यदन्तरमलं प्रविशन् विवेदी कामः कथं पुनरस्य मनुष्यकेत विद्धस्वपद्यवतिदपदे पत्रिभिरन्दिराज्ञो बालोऽपि सन्नुपगतस्तपसेवनानि तस्मादादे ध्रुवगतिं गृहते प्रसन्नो दिव्यास्तु वन्ति मनयो यजुर्यथास्तात् यद्वेन मुत्पतगतं विजवाक्यवज्र विपृष्टपौरुषपदं निरगेपतन्तं त्रात्वार्थितो जगति पुत्रपदं चलभे लेभे दुग्धा वसोनिवसुता सकलानिकेन आवेरसा वृषभ आस सदेवि सूनुः गोवीततारसमुद्रे जलयोगचर्यां यत्पारमहंस्य वृषयः पदमामनन्ति स्वस्थप्रशान्तकरुणः परिमुक्तसङ्गः सत्त्वे सममास भगवान् भयशीलशाचो साक्षात् स यज्ञपुरुषस्तपनीयवर्णः छन्द्रोमयोमखमयोऽखिलदेवतात्मा वाचो बुभूवृषतीश्वसतोऽस्य नस्तः मत्स्यो युगान्तसमये मनुलोपलब्धः क्षोणीमयो निखिलजीवनिकायकेतः विस्रंसितानुर्भये सहिते मुखान्मे आदाय तत्र विजहारवेदमार्गान् क्षीरोददामवरदानवियूथवानां वत्सदामृतलब्धय आदिदेवः पृष्ठेन कच्छपवपुर्विददारदोत्रम् इन्द्राक्षणोद्रिपरि परिवर्तकशानकण्डुः त्रिविष्टपोर्भयः सरसिंहरूपं कृत्वा ब्रह्मद्भूतिकं च करालवक्त्रं दैत्येन्द्रमाशुमतयाभिपतन्तमाराजे उरोदिपात्यविददारणखी स्फुरन्तम् अन्धःसरस्युर्बलेन पदे गृहीतो ग्रहेण योधपतिरम्बुजहस्तार्थः आदेहमादिपुरुषमाखिललोकनाथ तीर्थश्रवणश्रवणमङ्गलनामधेय श्रुत्वा हरिस्तमरणार्थ्यमनप्रमेयः चक्रायुधः पदगदादिविधाधिभूतः चक्रेण नक्रवदनं विधिवाट्य तस्मादे हस्ते प्रगृह्य भगवान् विमयोज्जहार ज्यायान् गुणेन वरजोऽभ्यदिते सुतानां लोकान्यचक्रमहिमान्यसदाधियज्ञः क्ष्मां वामनेन जगृहे त्रिपदच्छलेन याञ्चामृते प्रतिचरन् प्रभुर्नजालाञ्चान्यः नार्थो बलेयमनुक्रमपादशौच मापशिखाधृतो विबुधाधिपत्यं
यो मे प्रतिष्ठितं